नमस्ते सदा वत्सले मातृभूमे नमस्ते सदा वत्सले मातृभूमे त्वया हिंदु भूमे सुखं वर्धितोऽहम् तत्वेशकायो नमस्ते नमस्ते तत्वेशकायो नमस्ते नमस्ते प्रभो शक्तिमन हिंदुराष्ट्रांग भूता प्रभो शक्तिमन हिंदुराष्ट्रांग भूता इमे सादरं त्वां नमामो वयम् इमे सादरं त्वां नमामो वयम् त्वदीयाय कार्या कटियम् त्वदीयाय कार्याय बद्धा कटियम् शुभामाशिषन्देहि तत्पूर्तये शुभामाशिषन्देहि तत्पूर्तये अजय्याञ्च विश्वस्य देहिश शक्तिम् अजय्याञ्च विश्वस्य देहिश शक्तिम् सुशीलं जगत्येन नम्रं भवेत् श्रुतं चैव यत्कण्टकाकीर्ण मार्गम् श्रुतं चैव यत्कण्टकाकीर्ण मार्गम् स्वयं स्वीकृतं नः सुगं कारयेत् स्वयं स्वीकृतं नः सुगं कारयेत् समुत्कर्षणुः श्रेयसस्येकमुग्रम् समुत्कर्षणुः श्रेयसस्येकमुग्रम् परं साधनं नाम वीरव्रतम् परं साधनं नाम वीरव्रतम् तदन्तःस्फुरत्वक्षयाधेयनिष्ठा तदन्तःस्फुरत्वक्षयाधेयनिष्ठा प्रदन्तः प्रजागर्तु तीव्रानिशम् विजेत्री च नः संहता कार्यशक्तिर् विजेत्री च नः संहता कार्यशक्तिर् विधायास्य धर्मस्य संरक्षणम् विधायास्य धर्मस्य संरक्षणम् परं वैभवं नेतुमेतत् स्वराष्ट्रम्